भीमरूपी महारुद्रा वज्रहनुमान मारुती वनारे सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला ऊठवि बले सौख्यकारी शोकहर्ता धूत वैष्णव गायका दीनानाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता सिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजागे उचली बाहो आवेशे कालाग्नि कालरुद्राग्निवेकता कार कापति भये ब्रह्माण्डे मायिली नेणु आवळे दन्तपङ्कती नेत्राग्निलिल्या ज्वाळा भुकुटी ताटिल्या वळे उच्छने मुरडिले माथा किरिटि कुंडले वरे सुवर्ण कटी का सोटी खंडा किंकिनी लांगला थकारे पर्वता ऐसा नेतका सडपातू चपणांग पाहता मोठे महाविद्युल्लतेपनि कोटि कोटिचा कोटि उड्डाणे जे उत्तरे कडे मन्दा सारिखा तृणु क्रोधे उत्पाटिला बले मनोगति मनासे टाकिले मागे गति नसे तु अनुपासोनि ब्रह्माण्डा एव जातसे सी तुळणा कोठे मेरु मन्दारधाकुटे ब्रह्माण्डा भोगते वेढे वज्रपुच्छ तयासि पूर्णा कैचि ब्रह्माण्डि पाहता न से आरक्तदे डोळा ग्रासिले सूर्यमण्डला वाढता बाढता वाढे भेदिले शून्यमण्डला धनधान्य धान्य पशुवृद्धि पुत्रपौत्र समस्त हि पावती रूप विद्यादि स्तोत्रपाठे करोनिया भूतप्रेत समन्धादि रोग व्याधि समस्त हि नासति ूटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोके लाभे शो भले भले दृढदेवो निःसन्देवो संख्याचन्द्रकलागुणे रामदासे अग्रकर्णु कपिकुलासिमण्डणू रामरूपे अन्तरात्मा दर्शने दोष नासति भीमरूपे महारुद्रा वज्रहनुमान मनारी अञ्जनी सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला ऊठवि बले सौख्यकारे शोकहर्ता धूत वैष्णवगायका दीनाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवंता पुण्यशीला पावना परितोषका ध्वजाङ्गे ऊचलि बाहो कालाग्नि देखता कापति भये ब्रह्माण्डे मायिली नेणो आवळे दन्तपङ्कली नेत्राग्निलिल्या ज्वाला भुपुटी बळे वळे कुच्छले माथा किरिटी कुण्डले वरी सुवर्णघटिका सोटी घण्टा किङ्किनीलाङ्गला ठकारे पर्वता ऐसा नेटका सलपातळु चपलाङ्गा मोठे महाविद्युल्लते परि कोटि च कोटि उड्डाणे झे पावे उत्तरे कडे सारिखा तृणु क्रोधे उत्पाटिला बले आणिला माकुटी नेला आला गेला मनोगती मनासे टाकिले मागे गतीसे तुळणा नसे अणुपासो नि ब्रह्माण्डा एव ढावोत जातसे तयासी तुळणा कोठे मेरुमन्दार धाकुटे ब्रह्माण्डा भोमते वेढे वज्रपुच्छे तरुषके तयासि पूर्णा कैचि ब्रह्माण्डि पाहतानसे न से आरक्तदे डोळाग्रासिले सूर्यमण्डला वाढता वाधे भेदिले सूर्यमण्डला धन धान्य पशुवृद्धि पुत्रपौत्र समस्त हि पावती रूप विद्यादि स्तोत्रपाठे करोनिया भूतप्रेत सम्बन्धादि रोग समस्त हि नासति तूटति चिन्ता आनन्दे भीमदर्शने हे धरा श्लोके लाभे शोभले बले दृढदेवो निःसन्देवो चंद्रकला गुणे रामदासे अग्रवर्णु कपिकुलासि मण्डणू रामरूपे अन्तरात्मा दर्शने दोष नासति भीमरूपी महारुद्रा वज्रहनुमानमारुती वनारी अञ्जनी सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला ऊठवि बले सौख्यकारी शोकहर्ता धूतवैष्णवगायका दिनानाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता भव्यसिंदूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वे उचलि बाबो आवेशे लोटला पुरे कालाग्नि देखता कापति भये ब्रह्माण्डे माईली नेणो आवळे दन्तपङ्कली नेत्राग्नि चालिल्या ज्वाळा भुपुटी ताटिल्या बले उच्छते मुर्डिले माथा किरिटी कुंदले वरी सुवर्णकटिका कटिका सोटी घंडा किंकिनिलांगला ठकारे पर्वता ऐसाने टका सडपातलू जबलांग पाहता मोठे महाविद्धुल्लते परी उटिचा कोटि उड्डाणे जे पावे उत्तरे कडे मन्दात्री सारिखा द्रोणु क्रोधे उत्पाटिला बले आणिला मागुति नेला आलागेला मनोगति मनासे टाकिले मागे गति से नसे अनुपासो नि ब्रह्माण्डा एव धावो तजातसे तयासे तुलना कोठे मेरुमन्दार धाकुटे ब्रह्माण्डा भोगते वेढे वज्रपुच्छे तनूषके तयासि तूरणा कैचि ब्रह्माण्डिता ग्रासिले सूर्यमण्डला बाढता वाढे भेदिले शून्यमण्डला धनधान्य धान्य पशुवृद्धि पुत्रपौत्र समस्त हि पावतीरूप विद्यादि स्तोत्रपाठे करोनिया भूतप्रेत सम्बन्धादि रोगव्याधि व्याधि समस्त हि नासति ूटति चिन्ता आनन्दे भीमदर्शने हे धरा श्लोके लाभे शोभले बले दृढदेवो संख्या चंद्रकला गुणे रामदासे अग्रगर्णु कपिकुलासिमण्डणू रामरूपी अन्तरात्मा दर्शने दोष नासति इति श्रीरामदासकृतसङ्कटनिरसनम् मारुस्तोत्रं सम्पूर्णम्